वन्दे वन्देवाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं दधानाकरपद्माभ्या अक्षमाला कमण्डला देवी प्रसीदतुमयी ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चन्दकोपास्तकैर्युता प्रसादं तनुते मह्यां चन्द्रघण्टेति विश्रुता सुरा सम्पूर्णकलशं रुधिराप्लुतमेव च दधानहस्तपद्माभ्यां कूष्माण्डाशुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरध्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायिनी शुम्भं देवी देवि दानवघातिनी एकवेणी जपाकर्णा पूरनग्ना खरास्तिता लम्बोऽकर्णिका कर्णि तैलाभ्यक्तशरीरिणि वामपादोल्लसल्लोहा वर्धन वर्धनमूर्ध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुम्भं दद्यान् महादेव प्रमोददा सिद्धगन्धर्वयक्षाद्यैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी ఇతి శ్రీ నవదుర్గ స్తోత్రం సంపూర్ణం